सस्पदः अनां सुरन्वान्वितसाधनं साङ्गं सायुधं सहावानं शक्तिं पत्नीपुत्रपरसमेतं गणपति नमः। लोकपालिकीम् आवाहयामि स्थापयामि पूजयामि। ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। ओम श्री महागणपति नमः। आवाहयामि आसामि स्थापयामि पूजयामि। ओम गणेशाय विद्महे गणपति धीमहि तन्नो दन्ति प्रचोदयात्। गणाधिपति सुप्रीतो सुप्रनरो मम इष्ट काम्यर्थ प्रसिद्धिरस्तु। वक्रतुंड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्य सर्वदा। ओम विघ्नेश्वराय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। कलशस्य मुखे विष्णु कंठे रुद्रसंहितः मूले तत्र शिवं मध्ये मातृसुतः स्तौ सागर सप्तपि वसुंधरा ऋग्वेद यजुर्वेद सामवेद अधुरं अंगच्छ सरस्वतं कलशं संहितः। गंगे च यमुने च गोदावरी नर्मदा सिंधु कावेरी जलस्मिन् सन्निकुरुं कावेरी तुङ्गभद्रा च कृष्ण च गौतमी च विख्यातं पंचगंगा प्रकीर्तितः। कलशोदकेन पूजा द्रव्येण देवानाम् आत्मानं संप्रोक्षेण अपवित्रपात्रं स्मरेत्। पुंडरीकाक्षः पुंडरीकाक्षः सभन्तर सूचिः। श्री लक्ष्मी स्वामी ध्यायामि ध्यानं समर्पयामि। शांताकारं भुजाकाशनं पद्मनाभं सुरेशं विश्वदारं गणसदृश्यं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योर्धन्यगम्य वन्दे विष्णु बहुवैहारं सर्वलोकैकनाथं। संसारसागर निमज्जनमिहमानं दीनं विलोकाय विभो करुणनिजमां प्रह्लादकेन परिहार परोतार लक्ष्मी नृसिंह ममादेहि करवालम्बम्। संसारसागर मधुरमगमूलं सम्प्राप्यं दुःखं ससर्वसमुकुलस्य दीनस्य देवस्य पुरुषस्य लक्ष्मी नृसिंह ममादेहि करवालम्बम्। श्रीमात्मगीतं चक्रपाणि भोगीन्द्र भोगमनिरञ्जित पुण्यमूर्ति योगिशाशरण्य भगवद्दीपोत लक्ष्मी नृसिंह ममादेहि करवालम्बम्। ब्रह्मेन्द्र रुद्र मर्दगी गिटा कोटि संगट्टि तांग्रिक कमलामल कांति कान्तः लक्ष्मी लवस्वरूर राजांस लक्ष्मी नृसिंह ममादेहि करवालम्बम्। संसार भीकर करीन्द्र करभिघात निष्पिष्टनाथ प्राण प्रयण भभूति संकुलस्य लक्ष्मी नृसिंह ममादेहि करवालम्बम्। संसार सागर विशाल कराल काल नक्रग्रस्त दिग्रस्य विग्रस्य रागजपुटस्य लक्ष्मी नृसिंह ममादेहि करवालम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णु यज्ञेश यज्ञ वसुनः विश्वरूपः ब्राह्मण्य केशव जनार्दन वासुदेवः लक्ष्मी नृसिंह ममादेहि करवालम्बम्। संसार वृक्षमबीजमन्त कर्म शाखायुतं कर्णपत्रमनङ्गपुष्यं हारुय दुःखं फलितं पततो दयालो लक्ष्मी नृसिंह ममादेहि करवालम्बम्। संसार घोर गहनो चिरतं मुरारो मारोग्रभीकर मुरति प्रशस्त अत्यस्य मत्य निगदां दुःखस्य लक्ष्मी नृसिंह ममादेहि करवालम्बम्। लक्ष्मी नृसिंह चरणाब्दमद्व्रतेन श्रोत्रं कृतं शुभकरं भुवि शङ्करेण ये तत्पन्तिमन्ति हरिभक्तियुक्ततेयन्ति तत्त्वा सर्वजमखण्डरूपं लक्ष्मी नृसिंह ममादेहि करवालम्बम्। एकेन चक्रमपरेण करेण शङ्कम् अन्येन सिन्धुतनयवलम्बतिष्ठन् वामरेतर्वद्वतिष्ठन् लक्ष्मी नृसिंह ममादेहि करवालम्बम्। माता नरसिंहच्च पिता नरसिंहच्च प्रथो नरसिंहो सखो नरसिंहो विग्रह नरसिंहो दहिन नरसिंहो लक्ष्मी नृसिंह ममादेहि करवालम्बम्। लक्ष्मीपते कमलनाभ वैकुण्ठ कृष्ण मधुसूदन पुष्करांश ब्राह्मण्य केशव जनार्दन वासुदेवः लक्ष्मी नृसिंह ममादेहि करवालम्बम्। प्रह्लाद नारद भक्तनाथ भक्तः नर्तपरिवाहन पारिजातः लक्ष्मी नृसिंह ममादेहि करवालम्बम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। ॐ। उग्रनरसिंहाय विद्महे वज्रनाथाय धीमहि तन्नो नरसिंह प्रचोदयात्। ॐ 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 उग्रनरसिंहाय विद्महे वज्रनाथाय धीमहि तन्नो नरसिंह प्रचोदयात्। हरि ओम्।